रसयति विजृंभणः आत्मशक्ति अमृतास्वाद प्रमोद रसिको युवा। यथा अन्यथापि युवानः शक्त्यादिरसिकाः भवन्ति, एवं स्वात्मशक्ति अमृतास्वाद जन्य प्रमोदं रसयति इति आत्म आस्वाद प्रमोद रसिकः युवा इत्यादि च असंकुचित विभवः परमेश्वरः। आपादतः ये परमेश्वरस्य एव सुशिक्षादि कृत्यानि भवन्ति इति यावत् सिद्धान्त्यते। सोकामयता बहुश्यामत् इति बहुवचन बहु प्रपंच भावनात्मक भावनाय आत्मनो मायालक्षणं मिच्छारूपां शक्तिम् आश्रयति स तपोतप्यत इति तपस्वरूपिकया ज्ञानात्मिकया शक्त्या सकलजीव कर्मानुगुण तत्तत् शक्ति शरीर सामग्रीम् आलोचयति। आलोच्यत संकल्प सकल कर्ण विशुद्धया क्रियाशक्त्या इदं सर्वम् असृजत्। तत्र ज्ञानेच्छा क्रिया चित्परादिषु सृष्टिक्षोन्मेषः भवति क्रियाशक्त्या। इदं सर्वम् असृजत् इति क्रियाशक्त्येरन्वयः। इति इच्छादिशक्तिभित्तौ निखिल चित्रम् अनुक्वसृजति इच्छाशक्तिभित्तौ। स्वात्मस्वभित्तौ अर्थात स्व इच्छाशक्तिभित् तत्स्पन्दकारिकायां स्वस्मिन् स्वात्मस्वभित्तौ अर्थात स्वस्मिन्नेव स्वयमेव भित्तिः स्वयमेव यत् सृष्ट्यादि चित्रं तत्र लिखितम् और स्वयमेव तदात्मना स्वयं स्फुरति। अत एव भवति इदं सर्वम् असृजत् क्रियाशक्तिः और निखिल जगत् उन्मीलयति तत्सृष्ट्वा तदेवानुप्राविशत् ज्ञानशक्तिः और इच्छा ज्ञान क्रियाशक्तिः सुशिक्षा। सुशिक्षा भवति क्रियाशक्ति सृष्टुम् इच्छा सुशिक्षा। तो तत्सृष्ट्वा तदेवानुप्राविश इति सकलकार्यजातम् अनुप्रविश्य शक्तित्रय संबंधेन त्रिगुण भिन्न मूर्तित्रयादि रूप प्रपंच रूपो भवति। तदिह श्री गुरुभ्यो नमः। तदिति तस्मात् संहारस्य परमेश्वर कर्तृकत्वात् इति इह संसारे सर्वसंहारे निमित्ते सर्वशक्ति सर्वज्ञस्य शिवस्य महिमा निमित्तस्य शिवस्य सर्वसंहारे निमित्ते सर्वशक्तेः सर्वज्ञस्य तदिह सर्वशक्तेः सर्वज्ञस्य शिवस्य महिमा केन विज्ञायते। अचिन्त्य महिमावतः शिवस्य एव तद्भवति और त्रिदेवानां नहि अनेन भंग्या परमेश्वरस्य त्रिदेवोत्तीर्णत्वम् अपि सूच्यते। न हि द्वेष्टि पिता पुत्रम यो निगृह्याभिशिक्षये तत्र शिवार्गमणिदीपिकाकारेण तत्र संहारस्य भाविसृष्टि रूपत्वात् भाविसृष्टेः पूर्ववर्तित्वात् संहारे ईश्वरे क्रौर्यत्वादिकं न भवति। अन्यत्रापि वैषम्य निर्घृण्यादि अधिकरणे तत् स्पष्टीकृतं, किन्तु अत्र परमेश्वरस्य तत्र निग्रह इत्यस्मिन् परमेश्वरस्य कश्चित् द्वेष्यः नास्ति। तत् कथं नास्ति? न द्वेष्टि पिता पुत्रं यो निगृह्यापि शिक्षयेत्। एवं यदि परमेश्वरस्य क्वचित् दैत्यादि संहारे क्रोध संभावितः तथापि नासौ तमो मूलकः। अनायस्तानना देवी स्तूयमाना सुरर्षिभिः मोचासुरदेहेषु शस्त्राण्यस्त्राणि चेषु। क्रोधेन तु दन्तान् चटत् कुर्वाणः क्रोधरक्ते क्षणः भवति नेत्रे विस्फारः रक्तिमा याति। तद्देव्याः
असुरादिनिग्रहसमये तन्न भवति। अनायस्तानना आनना मुखम् अनायस्तः। तो अनायस्तानना तर्हि एव भवति यतो हि तमोमूलकं तद्देव्याः युद्धादिकं न भवति। अन्यत्रापि उक्तं कैर्जीव्यते हि कुपितान्तकः दृष्ट्वैव किं न भवति प्रकरोति भस्म सर्वासुरानलिषु यत्। रामचंद्र शर्मा जी आगता प्रहिणोषि शस्त्रम् लोकान् प्रयान्तु रिपवोऽपि हि शस्त्रपूता इत्थं मतिर्भवति ते शोभितेति साधि। तत्र यद्यपि परमेश्वरस्य क्वचित् दैत्यसंहाराः क्रोधसम्भावितः तथापि नासौ तमोमूलकः। तत्र तमसः त्रिगुणान्तरवशवर्तित्वेन एव तमसः उद्रिक्ततमसः देव्याः परमेश्वरस्य वा असुराणां निग्रहादिकृत्यं न भवति, सहजं भवति। तमसः परस्ताद् इत्यादि वचन विरोधात् आदित्यवर्णनं तमसः परस्ताद् परमेश्वरस्य तमो गुणत्रयातीतत्वात्। किन्तु क्रोधमाहारयन्ति प्रम इति रामायणोक्तिरीत्या दुष्टनिग्रहार्थम् आहार्यः तदवश्य एव। तो तत् लीला तत्र उक्तं केन वाल्मीकिना जस काशीय तस चाहिए नाचा कहो सुनौ जस प्राकृत राजा जस काशीय तस चाहिए नाचा। जस चाहिए तस अर्थात लीलावतारे यथा लीलानाट्यं यथा अपेक्षते तथैव भवता व्यवह्रियते। तो तत्रापि स्थायिनः अभिनेयत्वं भवति। इदानीं किं भवति लक्ष्मण बाणशरासन आनो सौखोपार्यत विशद किसानो सड़सन विनय कुटिलसन प्रीति अधिकोदी सुंदर नीति कामी क्रोधी सन हरिकथा पीस ऊसर बीज भये फल जता। तो तत्र भगवतः समुद्रं पति यः कोपः भवति तच्च अभिनेय एव भवति। लीलायां यत्किमपि भगवता चेष्टितं तत्सर्वम् अभिनेयं भवति, अविधेयं न भवति, अनुमेयं न भवति। तो तत्र क्रोधमाहरन्ति आहारयन्ति क्रोधम् आसाद्य। अन्यत्रापि यथा पूतना संहारे भगवताः विषं पीतं, तो विषं क्रोधेन विषं पीतं। तत्र पूतना ये भवता स्मर्यते लीला शिवम मणि जी। जी स्वामीचरणः। पूतना संहार से लीला वर्तते। तो जी सकोपः कोपेन सह भगवता अर्भग शिशुमूर्तिं धृत्वा पूतनायाः विषं प्राणान् एव भगवान् आहृतवान्। तो तत्र क्रोध इति अत्र भवति क्रोधमाहारयन्ति अनेन तमोगुणस्य कार्ये यद्वा तमोगुणे वशवर्तित्वं परमेश्वरस्य न भवति। आगमसिद्धान्तम् एतत् मायाधस्तनीयः प्रकृत्यधस्तनीयेषु मनोबुद्धि अहङ्कारेषु एव परिचिन्नः माया प्रमाता भवति। गुणत्रयावच्छिन्नः गुणत्रयेभ्यः स भवति। यस्तु एभ्यः अतीतः अर्थात विद्या तत्र मायोर्ध्वे स्थितः प्रमाता तस्य गुणत्रयेभ्यः अपशुशक्तिः पशुमातरः अपशुशक्तयः अपशवः शुद्धविद्यासु शुद्धार्थेषु वर्तमानाः धर्माः अणवः भवन्ति अपशवः। तो ब्राह्म्यादि क्रोधादीनां ये याः जनयित्र्यः देव्याः भवन्ति ताः अत्र शक्तिवत्स तम् अनुपालय। और मायाधस्तनीयेषु ताभिः भ्रामितः पीठेश्वर्या महाघोरा मोहयन्ति मुहुर्मुहुः इति कृत्वा ता अधोधः भुवनेषु अणुं निपातय दुष्टनिग्रहार्थम् आहार्य तद्वद एव। अर्थात क्रोधमाहारयन् यः यस्य
वशे न भवति, यः यस्य वशे भवति तदैव आहर्यते। तो एवं रजः तमः इत्यादिभ्यः सीता ये किं वर्तते गीतासु कैर्लिङ्गैः स्त्रीन् गुणात् त्रैगुणानि कैर्लिङ्गैः स्त्रीन् गुणान् एतान् अतीतो भवति प्रभुः किमाचारः कथं चैषां स्त्रीन् गुणान् अतिवर्तते। तत्र रिक्तं गुणा गुणेषु वर्तन्ते इति मत्वा न सज्जते। तो क्रोधादि प्रसंगे तमोगुणम् आसाद्य और रजोगुणं वा आसाद्य अपि भगवतः तेभ्यः उत्तीर्णत्वे गुणत्रया अनवच्छिन्नत्वे बाधा न आयाति। ज्ञानं सकल प्रपंचगता शेष विशेषापत्ये विशेषापरोक्ष आपरोक्ष्यम्। तो तद्विद तत् एतावता क्रोधादीनां तमः मूलकानां परमेश्वरे स्थितिर्न भवति अथवा परमेश्वरेण तत्र सम्बन्धः न भवति इति ज्ञापयित्वा ज्ञानं वैराग्यम् इत्यनेन सकल प्रपञ्चगत अशेष विशेषापरोक्षम् प्रपञ्चे वैराग्यं निर्तिशय स्वात्मानन्दानुभव प्रयुक्तं सकल विषय वैतृष्ण्यं। तत्र केवलं विषय वैतृष्ण्यं किं स्यात्? विषया विनिवर्तन्ते निराहारस्य देहिनः रसवर्जं रसोप्यस्य परं दृष्ट्वा निवर्तते। तो अत्र रसवर्जं रसोप्यस्य परं दृष्ट्वा निवर्तते। यत् रसवर्जं अस्य परः परानन्दः यदुत्पद्यते रसवर्जं तद्भवति परं दृष्ट्वा। अर्थात निर्तिशय स्वात्मानन्दानुभव प्रयुक्तं सकल विषय वैतृष्ट्यं भवति वैराग्यं। पातञ्जलेषु तो किं वर्तते दृष्टवदानुश्राविक विषय वैतृष्ट्यं भवति वैराग्यं, वशीकारः भवति वैराग्यम्। तदत्र न स्वीकृतं शिवार्कमणिदीपिकाकारेण निर्तिशय स्वात्मानन्दानुभव प्रयुक्तं। निर्तिशय अर्थात तत्र स्वात्मानंद लवीभूत ब्रह्मात्यानंद संततिः लाम सहस्रनामसु वर्तते। एक किं वर्तते एकः वर्तते मनुष्याणाम् आनन्दः। मानुष्यम् आनन्दम् अपेक्षा प्रजापतीनाम् आनन्दपर्यन्तम् एकशतगुणितं कृत्वा तदनन्तरं भवति परमानन्दः। ततोपि अधिकं भवति स्वात्मानंद, निरतिशय स्वात्मानंद। स्वात्मानंदे सातिशयत्वं न भवति, यतो हि स्वात्मानंदे एव आत्मनि सद्वितीयत्वं न भवति। अतएव आत्मानंदे न्यूनातिरेकित्वं क्वचित्कं कादाचित्कत्वं तत्सर्वं न भवति। तो निरतिशय स्वात्मानन्दानुभव प्रयुक्तं सकल विषय वैतृष्ण्यं भवति वैराग्यं। रागाभावः केवलं रागस्य अभाव एव तत्र विषय तत्र वैराग्यं न भवति। ऐश्वर्यं सकल प्रपंच नियमनशीलत्वं। तत्र ऐश्वर्यं पुरापि प्रोक्तं पारमैश्वर्यं तत्र नियमन व्यापनशीलत्वं धारकत्वं और नियमनशीलत्वं। तपसृष्टिकाले सृष्टव्यवस्तु जाता लोचनम्। तपः सृष्टिकाले तद्धि तपः तत्र ब्रह्मण तत्राख्यानं भागवतादौ वर्तते। ये तकार पकार इति अक्षरद्वयम् आकर्ण्य हिरण्यगर्भः तपश्चिरणवान् और तेन तपसा तस्य सृष्ट्यादि योग्यता समुत्पन्ना। अत्र तस्मिन् प्रसंगे तु उक्तं परमेश्वरः क्रियाशक्तिम् आसाद्य एव सृष्ट्यादीन् सम्पादयति। तो अतएव इहापि तपसा एव सृष्टिः जायते। तपः सृष्टिकाले स्रष्टव्यवस्तु जातालोचनं सत्यम् अनुत्तरराहित्यम् अनृतराहित्यम्। अन्यतराहित्यं सत्यं तत्र अन्यथापि सत्यं नाम ज्ञानं वैराग्यम् ऐश्वर्यं सत्यम् इति एकैकं कृत्वा अत्र परिभाष्यन्ते। सत्यम् अनृतराहित्यं वेदागमादि सत्यैकरूप भजनवक्तृत्वं वा अनृतराहित्यं तत् अनृतं भवति वचोभिः
मनसा बुद्ध्यादि यथा अध्यवसायः तथा तदनुरूपं वचोभिः यद् न निरूप्यते तस्य नाम भवति अनृतम्। तस्य अभावः सत्यं। वैदागमादि सत्यैकरूप वचन वक्तृत्वं वा। तो एक हृदम भवति हृदम च सत्यम च वेदात् तपसो त्यजायत। सत्यम तो अनृतराहित्यम और हृदम भवति वेदादि शास्त्रेषु आगमादिषु एक रूप वचन वक्तृत्वम। अर्थात अशेष तात्पर्यम पुरतः निधाय अशेष तात्पर्यम पुरस्कृत्य प्रतिपदम प्रतिमंत्रस्य प्रति पदस्य पदार्थ अक्षरग्रहणादिषु या प्रवृत्तिर्भवति तस्य नाम सत्यम इति अर्थांतर ऊहे अस्य नाम सत्यम सत्यम भवति इति अप्पय्य दीक्षितः। क्षमा भक्तापराध सहिष्णुत्वं नमः सहमानाय। ये तत्र रुद्र्याम् आगच्छति शिवं मणिजी सहमानाय आव्याधीनां पतये नमः। सहमान सहते भक्तानाम् अपराधान् सहते तितिक्षते इति सहमानः। तद् क्षमा भवति। धृतिः धैर्यं धैर्यम् इमा रुद्राय स्थिरधनवने गिरस्थिराय स्थिरधनवने नमः। श्रुतिप्रसिद्धं जगद्धारणं जगद्धारकत्वं वा। सृष्टुत्वं प्रपंच निर्मातृत्वम् आत्मसंबोधः स्वात्मानन्दामृतास्वादः। अधिष्ठातृत्वं प्रपंचरूपं शरीरम् अनुप्रविश्य वर्तमानत्वं भवति अधिष्ठातृत्वम्। कानिचित् स्वरूप नित्यतया कानिचित् प्रवाह नित्यतया तिष्ठन्ति इति नित्यम्। चित् स्वरूपतया अवस्थिति नित्यत्वम् अथवा चित् प्रवाह नित्यतया अवस्थितिः भवति नित्यत्वम्। अत्र त्रैकालिकबाध्यत्वाभावः नित्यत्वं न स्वीकृतं, किन्तु ज्ञान स्वरूप नित्यता कानिचित् स्वरूप नित्यता स्वरूपतः एव नित्यत्वम् और प्रवाह नित्यता तत्र प्रपञ्चावच्छिन्नत्वेन अपि आत्मनः यदि अनित्ये प्रपञ्चे प्रविष्टः सन्नपि यदि तत्स्वयं न भवति कूटस्थोऽक्षरमुच्यते यत्स्मादक्षरमतीतोऽहम् अक्षरादपि चोत्तमः तोऽस्मि लोके वेदे च प्रतितः पुरुषोत्तमः इति कृत्वा तादृशं नित्यत्वम्। अत्र ज्ञानात्मसम्बोधयोर्विवक्षितं भेदं सम्मति अंतरोदाहरण व्याजेन दर्शयति अशेष विषयः। अंतरोदाहरण व्याजेन अशेष विषयः एतावता यत् प्रोक्तं तत्तु ज्ञानात्मसम्बोध इत्यादिकं प्रोक्तं। ज्ञान आत्मसम्बोधयोर्विवक्षितं भेदं ज्ञानं तत्र भवति ज्ञप्तिमात्रत्वं ज्ञानशक्तिमत्ता भवति ज्ञानम् और आत्मसम्बोधः प्रत्यवमर्शः आत्मनः ज्ञानम् केवलं ज्ञानं ज्ञप्तिमात्रत्वम् और आत्मनः आत्मज्ञानम् इति अनयोर्भेदः भेदं सम्मति अंतरोदाहरण व्याजेन दर्शयति। तदनन्तरं ज्ञान और आत्मज्ञानयोर्भेदः उदाहरणान्तरेण दर्शयति अशेष विषयः। शेष विषय को शक्तित्रय ज्ञानेच्छा क्रिया शक्ति मध्ये क्वचित् किंचित प्राधान्येन रजसत्तमोभिः त्रिगुणैः ब्रह्मविष्णु रुद्राणाम् उपाधिरूपैः ब्रह्मविष्णु रुद्राणां तनुरूपैश्च भिन्नं परस्परविलक्षणं येन मूर्तित्रयं तन्मुख प्रपञ्च शरीरो भवति इत्यर्थः। शक्तित्रयः तत्र शक्तित्रयरूपेण और तदवच्छिन्नत्वेन ब्रह्मविष्णु रुद्रादि रूपान्
धारयन् तत्प्रमुखप्रपञ्चशरीरो भवति। क्वचित् क्वचित् किञ्चित् प्राधान्येन रजसत्त्वतम इत्यादि तादात्म्येन त्रिगुणात्मकः भवति, प्रपञ्चशरीरः भवति। और क्वचित् मूर्तित्रयं तत् मुखप्रपञ्चशरीरो भवति। त्रयरूपेण स्वात्मानं बिभर्ति, अत एव प्रपञ्चशरीरो भवति। जो चिदचित् निखिल प्रपञ्चशरीरात् शरीरत्वम् इति पूर्वम् अस्माभिः महता विस्तरेण मीमांसितम्। तत्र विचार्यम्। ननु अस्मिन् मन्त्रे प्रतिपाद्य सर्वसंहर्ता परमेश्वर इति उपपन्नं तस्य प्रतिष्ठात्वेन वर्ण्यमानः परमेश्वर इति प्रतीते इत्याशङ्का निवारणाय यत्र स इत्यस्य विवक्षितमर्थं दर्शयति तदिहेति तस्मात् सर्वसंहारस्य परमेश्वर कर्तृकत्वादिह सर्वसंहारे निमित्ते सर्वशक्तिः सर्वज्ञस्य शिवस्य महिमा केन विज्ञायते न केनापि इत्यर्थः सर्वसंहर्ता परमेश्वरः। अत्र पुनः लिख्यते सर्वज्ञस्य सर्वशक्तेः सर्वसंहारोपयोगी सार्वज्ञशक्तिमतः। तत्र संहारकत्वमात्रम् और सर्वसंहारकत्वम् इति उभयोः भेदः अत्र उभयोः भेदः वर्तते, भेदः प्रतिपाद्यते। संहारकत्वं तु रुद्रस्यैव, सर्वसंहारकत्वं भवति परमेश्वरस्य। तो सर्वशक्तिमत्तः सर्वसंहारकत्वे सर्वशक्ति सर्वसंहारकः उपयोगितया सार्वज्ञ सर्वशक्तिमतः। यह सर्वसंहारकः तस्य सर्वज्ञ सर्वशक्तिमत्ता और सर्वज्ञत्वं नूनं स्यात्। येषु विना कश्चित् जीवविशेषस्य देवताविशेषस्य वा तत्र केवलं संहारकत्वम् एव तावत् भवितुं शक्यते, सर्वसंहारकत्वं नहि। यस्य सर्वसंहर्तृत्वम् उक्तं तत्र खलु सर्वविषयज्ञानशक्तिमत्वेन अपरिच्छेद्य महिमत्वम् अनुवेति, न तु तदधिकरणे। अतः सर्वसंहर्तस्य उपन्यासपूर्वकम् अपरिच्छेद्य महिमत्व उक्तिः। महिमनः परिच्छेद्यत्वं भवति एभ्यः किं नाम देशकालवस्तु इत्यादिभ्यः। येषु अपरिच्छिन्नत्वे सति एव सर्वज्ञत्वं सर्वशक्तिमतः, अत एव सर्वसंहारकत्वम्। संहर्तृविषयैव भवति तन्निर्वाहाय यत्र इति पदं छान्दस्त्वात् प्रथमार्थ एव योजनीयम्। अत्र छान्दत्वात् तत्र विभक्तिव्यत्ययः अत्र जातं। तत्र द्वितीया स्थाने मन्ये संहर्तृविषये द्वितीया विभक्ति मूले वर्तते। मूर्तित्रयं मन्त्रः को दत्तः? इमा रुद्राय स्थिरधनवने गिरः स्थिराय स्थिरधनवने नमः। धनवने गिरः इति वा अस्मिन् मन्त्रे प्रथमा विभक्तिः आर्षपाठः इति स्वीकार्यम्। सूत्रार्थम् उपसंहरति अत इति। इदानीम् अस्य सूत्रार्थम् अतश्च परं ब्रह्म परमेश्वरः सर्वकर्ता सर्वसंहर्ता नान्य इति सिद्धम्। इदानीं द्वितीयाधिकरणं भवति। अथाधिकरणम् अथात्राधिकरणम् अस्य भवति। अन्तिमम् अधिकरणम् एकम् अवशिष्टम्। प्रकरणात् च महान्तं विभुमात्मानं मत्वा धीरो न शोचति इति काठकीये नायमात्मा प्रवचनेन लभ्यन् न मेधया न बहुना श्रुतेन इति परमेश्वरस्य यैव प्रकरणात् च। तत्र परमेश्वरस्य एव सर्वसंहर्तृत्वम् इत्यस्मिन् किं प्रमाणम्? अग्रिमे सूत्रे प्रकरणात् च
महान्तं विहुमात्मानं मत्वा यत्र प्रकरणं परमेश्वरस्य इव प्रकरणं वर्तते अतैव सर्वसंहर्तृत्वं परमेश्वरस्यैव अत्र सिद्ध्यति न तु अन्यस्य कस्यचित् जीवविशेषस्य धीर्तायाः वा। अतश्च परं ब्रह्म परमेश्वरः सर्वसंहर्ता न अन्य इति अन्यव्यावर्तनपूर्वकम् एतावता परमेश्वरस्य सर्वसंहर्तृत्वं साधितं। सर्वसंहर्तृत्वं कुतस्मात् प्राप्तम्? अत्ता चराचरग्रहणात्। अत्ता चराचरग्रहणात्। अस्य शिवार्कमणिदीपिका श्वः विचारयिष्यामः। अद्य किञ्चित् चित्रग्रन्थचन्द्रिका अवलोक्यते। त्वं गुहा निखिलभावगुहनी त्वं गुहा निखिलभावगुहा हामयेन वपुषावतिष्ठसे पापयेन वपुषावतिष्ठसे यच्च यस्तव पतिर्गुहाशयः यच्च यस्तव यतिर्पतिर्गुहाशयः प्राणिचक्रमखिलं च तस्य पूः प्राणिचक्रमखिलं च यस्य पूः शिवशक्त्योः सर्वार्थमयत्वोद्भावनपूर्वकं शिवशब्दार्थ द्विधा शैवी शक्तिः भवति अर्थात्मिका शाक्ति शाब्दी षष्टि भवति विमर्शात्मिका अर्थात शक्त्यात्मिका। तो उभयोः शक्तेः निरूपणपूर्वकं शिवं निखिलप्राणिचक्रनगरीत्वेन रूपयन् उत्प्रेक्षयन् वा शिवः निखिलप्राणिचक्रनगरीत्वेन प्राणिचक्रे चक्रनगरी चक्र प्राणिचक्ररूपस्य निखिल तत्र ब्रह्मादिस्तम्भपर्यन्तं कालाग्न्यादि शिवान्तेषु प्राणिषु रूपयन् उत्प्रेक्षयन् वा शक्तिं गुहारूपेण उपमितां कुर्वन्। शक्तिः अत्र गुहास्थानीय और तस्मिन् शिवः स्थितः एवं रूपकं रूप उत्प्रेक्षा इत्यादि विधौ तत्र भगवत्या गुणानुकीर्तनं स्तुतिरिति नीत्या शक्तिस्तुतिम् आह। त्वं गुहा निखिलभावगुहिनी गुहनी गुह्यते आच्छाद्यते प्रविलीयते यत्र सा गुहा। तो निखिल भाव समस्त भाव प्रपंचस्य गुहिनी स्वस्मिन् यत्र गोपायसे स्वयं स्वस्मिन् किं प्रविलापयति स आच्छादयति। गुहायां प्रविष्टः इदानीमदृश्यः जायते एवं त्वयि सम्पूर्णं सृष्टिचक्रं त्वयि प्रविष्टः प्रविलीयते अतएव त्वं गुहा इत्यनेन उपमीयते। गुहां प्रविष्टः हृदयगुहा वा निखिलभावगुहिनी भामयेन वपुषा अवतिष्ठसे। ये भानाव प्रकाशः तन्मयः प्रकाशात्मकत्वेन शरीरेण तत्र त्वम् अवतिष्ठसे। क्व गुहायां यदानीं गुहायां गुहारूपिण्यां भगवत्यां सम्पूर्णं प्रपञ्चं प्रविलीयसे तदानीम् आत्मना प्रकाशात्मशरीरेण भवति अवतिष्ठसे। तत्र उक्तं शरीरं त्वं शम्भो शशिमिहिरवक्षोरुहयुगम् यद्वा अन्यत्रापि प्रोक्तं सर्वमयी देवी सर्वं देवी मयं जगत् अतोऽहं विश्वरूपां त्वां नमामि परमेश्वर। तो संपूर्णं विश्वजातं यस्मिन् प्रविलीयते गुहा स्थानीये गुहा अर्थात ये कंदरा इति रूपेण यथा पर्वतादौ कंदरा भवति तस्मिन् कंदरायां जनाः यत्किमपि स्यात् तत्सर्वं प्रविलीयते। एवं संपूर्णं सृष्टिप्रपञ्चं भगवत्यां प्रविलीयते और भगवती केवलं चिन्मात्र चैत्यवर्ज्य ये तो चैत्यं तो सर्वं प्रविलीनं तो चिन्मात्र रूपेण चितिमात्रतया भगवत्या अवस्थानं भवति
अर्थात प्रकाशात्मना भगवत्याः अवस्थानं भवति। यच्च यस्तव प्रतिर्गुहाशयः, गुहाया आशयः अर्थात गुहायाः आधारः। यद्वा गुहायां शेति इति गुहाशयः गुहायां स्थितः प्रपञ्चोत्तीर्णत्वेन सपतिः प्राणिचक्रमखिलं च यस्य पूः, यस्य अखिलं प्राणिचक्रम् एवं भूतो तव पतिः। ये पूः इति पदम् अत्र प्रसिद्धं वर्तते। प्राणिचक्रमखिलं यस्य पूः, पुरी इत्यस्य संक्षेपः पूः। अयि प्रकाश प्राचुर्य बंदर निलीय विमर्शात्मना स्फुरणशीले मातः निखिल भाव गुहिनी गुहा त्वं भामयेन वपुषा विवतिष्ठसे यथाखिलं प्राणिचक्रं तद यस्य पूः एवं भूतो यस्तव पतिः स गुहाशयः हि पदयोजक। तो न जी स्वामी जगन्नाथ। तो गुहा च हृदयमेव तत्र गुहाया सत्यं ज्ञानमनन्तं ब्रह्म यो वेद निहितं गुहायां सोऽस्नुते सर्वान् कामान् स ब्रह्मणा विपश्चितेति श्रुति अपि वर्तते। तच्च अहङ्रूपमित्यनेनैव ग्रन्थोत्कृतोक्तं प्रथमविमर्शपञ्चमश्लोके हृद्गुहाभिलषन् अभिलषन्नहन्तया। हृदयगुहायाम् अहन्तया अन्यत्र गुहा अत्र वर्तते। गुहा नाम हृद महाहृदानुसंधाने मंत्रवीर्यानुभवः। महाहृदः क्व वर्तते? अहमर्थस्य स्फुरणा महाहृदानुसंधाने। महाहृदे यत्र दन्तायाः आसमन्तात् प्रविलापनं भवति, केवलं शुद्धहन्ताया एव तत्र स्फारः भवति, तत्र भवति अहमर्थस्य स्फुरणा। हृदयगुहामभिलषन्नहन्तया इति दहराकाशो हृदयरूपो हृदय एवावस्थितः तत्र ब्रह्म प्रकाशत इत्यौपनिषदः। प्रकाशत नाम तत्र स्वप्रकाशत्वात् तत्र ब्रह्मणः स्वप्रकाशत्वेन ब्रह्मणः अभ्युपगमः भवति। अभ्युपगमः भवति इति आगमिकाः और अभ्युपगमः भवति इति वैदिकाः। शब्दस्वरूपा परा वाक्स्वरूपा शक्तिरिति शतिषु शतषु वचनानि सन्ति। कस्य? परमेश्वरस्य हृदयगुहायाम् अवस्थितेः उपोद्बलतत्वेन शतशः वैदिकाः आगमिकाः पौराणिकाः वा मन्त्राः उदाहर्तुं शक्यन्ते। शब्दजातमशेषं तु दत्ते शङ्करवल्लभः अर्थस्वरूपमखिलं दत्ते मुग्धेन्दुशेखरः। शब्दार्थयोः अशेषं शब्दजातं शङ्करवल्लभः अर्थात शक्तिः धत्ते धारयति। अर्धस्वरूपं मुग्धेन्दुशेखरः बालेन्दुशेखरः भगव शिवः अर्थस्वरूपं धारयति। अस्य तात्पर्यं किं? शब्दः भवति देवी और अर्थः भवति परमेश्वरः। यतो हि शब्दस्य वागार्थः इव सम्पृक्तौ, क्योंकि एकस्मिन् कुमार संभवी वर्तते। पवी भट्टी वागार्थाविव सम्पृक्तो वागार्थं प्रतिपत्ति जगतः पितरौ वन्दे। वन्दे पार्वती पर्व। अत्र इवकारः अत्र औपचारिकं स्यात् पादपूर्णार्थं। वागार्थाव इव सम्पृक्तो अर्थात वागार्थयोः औत्पत्तिकस्तु वाचा वाचः शब्दस्य अर्थेन सम्बन्धः इति सूत्रम् अपि दर्शनेषु प्रसिद्धम्। तो वागार्थयोः वागार्थौ इव सम्पृक्तौ यथा वागार्थौ इव इवकारः एवकार इव तत्र सावधारणं। वागार्थौ इव सम्पृक्तौ यथा वागर्थयोः नित्यसम्पर्कः भवति एवं वागार्थप्रतिपत्तये। तो तेन वागार्थयोः नित्यसम्बन्धे असति वाचम् आकर्ण्य तस्य अर्थः स्फुरणा कथं भवति? अर्थं वा वीक्ष्य किं नामधेय एतत् इति नाम्नः स्फुरणा न स्यात्। यतो हि वाचां शब्दार्थयोः नामरूपयोः नादविद्वोः अविनाभावः वर्तते। अत एव शब्द तत्र वागार्थयोः
शब्दः भवति शिवा शक्तिः देवी और अर्थः भवति शिवा। तत्र शब्दस्य तेजोरूपत्वं स्मर्यते अभियुक्ते तत्र शब्दस्य भवता यत् देवीरूपं प्रोक्तं तत्र स्वपरार्थावभासकत्वं शब्दस्य गुणाः सन्ति स्वपरार्थावभासकत्वम् इदमन्धन्तमः सर्वं जायेत भुवनत्रयं यदि शब्दा वयं ज्योतिः संसारं न दीप्यते। तो शब्दस्य तेजसवत् यथा तेजस सुवर्णादीनां स्वपरावभासकत्वं भवति मणियादीनाम् एवमेव शब्दस्य स्वपरावभासकत्वं स्वीक्रियते वैयाकरण इति। यदि शब्दा वयं ज्योतिः आसंसारं न दीप्यते तर्हि अन्धं तमः स्यात्। उपनिषत्सु अपि अस्तमिते सूर्ये किं ज्योतिर्भवति अस्तमिते चंद्रे किं ज्योति अस्तमिते अग्ने किं ज्योतिर्भवति अस्तमिते तारके किं ज्योतिर्भवति तदनन्तरं याज्ञवल्क्यः जनकाय शिक्षते यत् अस्तमिते तारके वागेव अस्य ज्योतिर्भवति। तत्र वाग्ज्योतिः स्वपरावभासिका शब्दात्मिका न स्यात् चेत् शब्दा वयं संसारे संपूर्णं जगदान्ध्यम् एव तावत् प्रसज्येत। अहन्तया हृद्विहाम् अभिलषन् इति अत्र अहमो भावो अहन्ता अहमिति प्रकाशप्रतिपत्तिरूपम् अप्ययम्। तत् ततः तलन्तं रूपम् अन्यथा हन्ता इति वैरूप्यं प्रसज्येत। अनुत्तरविमर्शलिप्योः समाहारतुल्येन सिद्धं। अनुत्तरविमर्शलिपिर्भवति अकारः अकारो अनुत्तर लिपिः हकारश्च विमर्शः विमर्शलिपि हकारः अनुत्तर अकारः अहमर्थः उभयोः अकारम् आरभ्य हकारपर्यन्ते सम्पूर्णान् सर्वापि मात्रका सर्वाणि मात्रकाक्षराणि अन्तर्भूतानि। अनुत्तर विमर्श लिपिलक्ष्य विग्रह तैत्तिरीयेऽपि अ इति ब्रह्म तत्र आगतमहम् इति ये तैत्तिरीये ब्राह्मणे एव तापनीयेऽपि कस्त्वमित्यहम् इति होवाच इत्येवमेव सर्वं तस्मादहमिति सर्वाविधानम्। तापनीयेऽपि वर्तते बृहदारण्यके वर्तते स आत्मानमेव आवीत अहं नामावहम्। तर्हि एव इदानीमपि सर्वो जना अमुकोऽहम् इति अहम् इति पश्चात् स्वात्मानं परिचाययति। एवम् अहं नाम अहम् इति सर्वाविधानं पर्यन्ते हंसस्वहं ब्रह्म भवति य एवं वेद इति अत एव परापञ्चाशिकायाम् अहमि प्रलयं कुर्वन्निदमप्रतियोगिनः विरूपाक्ष पंचाशिकायाम् अपि स्वपरावभासन क्षमा आत्मा विश्वस्य प्रकाशोऽसौ अहमिति स एक उक्तो हन्ता स्थितिरीदृशी तस्य इति उक्तम्। अथ च विमर्शात्मिकायां शक्तौ अन्तरलीन प्रकाशः स्वभावेन तिष्ठति इति भामयत्वं प्रकाशमानत्वं स्वप्रकाशात्मकत्वं प्रचुरप्रकाशयुतत्वमेव अत्र मयटर्थः। भामयत्वं तत्र प्रचुरप्रकाशयुतत्वं किञ्चित् विमर्शांश स्वीकारः अत्र भवति। अत एव मयट् इति पदेन प्रचुरप्रकाशयुक्तत्वं प्राचुर्ये अर्थे मयट् प्रत्ययः। तत्प्रकृतवचने मयट् इति सूत्रात् प्राचुर्येण प्रस्तुतं प्रकृतं तदुच्यते अनेन इति प्रकृतवचनं न तु अवयवार्थी मयट्। विकारे मयट् न भवति और अवयवार्थी भी मयट् अत्र न भवति। अंतरलीन प्रकाशात्मकेन वपुषा कृत्या अवतिष्ठते स्थितिं धारयति केवलं चित्प्रकाशरूपस्य शिवस्य कर्तव्य कार्यमपि आनंदात्मक विमर्श रूपया निफालयन्ति लोके लोकैः विमर्शाख्यया प्रतसे भवति इति सम्पुत्यन्तं यत्पुरा प्रोक्तं तस्यैव अत्र यापि व्याख्यायामपि सम्मुख्यन्तम् एव वर्तते। उभयोः शिवशक्त्योरुभयात्मकत्वम् एव मनसि निधाय तन्त्रागमे अन्यत्र प्रयोगो न दोषाय न विस्मर्तव्यम्। उक्तं च वरवस्यारस्यकारेण भास्वरानन्दनाथेन तत्र ललितासहस्रनामसु केचन नामा स्त्री
तत्र स्त्रीलिङ्गवाच्या, केचन पुंलिङ्गवाच्या, केचन नपुंसकलिङ्गवाच्या, कथमेतत् इति वीप्सायां लिखति भास्करानन्दनाथः यत् देव्याः लिङ्गत्रयातीतत्वात्, यद्वा लिङ्गत्रया परिचिन्नत्वात् लिङ्गत्रये अपरिचिन्नत्वात् वा, तो देवी स्त्रीरूपं विवर्तते, स्त्रीरूपं वा चिन्तयेत् तेन स्त्रीरूपं पुंरूपं वा चिन्तयेत् अथवा निष्कलं ध्यायेत् सच्चिदानन्दलक्षणम् इति तत्र देव्याः लिङ्गत्रयात्मकत्वम् और लिङ्गत्रयातीतत्वम् अपि भवति। एवमेव यः अपि आगमे अन्यतरप्रदोषः दोषाय न भवति इति न विस्मर्तव्यं। यच्चाखिलं प्राणिचक्रं तस्य तच्च यस्य पूः नगरं पुरी, एवं भूतो यः तस्य न दोषाय इति न विस्मरत। एवं भूतो यस्तव पतिः शिवचित् प्रकाशः। अत्र पतिः इति उक्ते यद्यपि शाक्तागमेषु अत्र कालकर्षिण्याः वाममार्गेण उपास्यत्वात् पूर्वम् उक्तम् एव, तत्र महाकविना एव उक्तं, तत्र वामस्य प्रशस्तिः उपरि प्रतिपादितं, तो तत्र भवति शक्तितत्त्वस्य प्राधान्यम्। शिवतत्त्वं तत्र अवरः मन्यते, तथापि अत्र प्राणिचक्रप्रसवे चक्रवसति शिवस्य पुरी। तव पतिः इति पत्युः, अत्र पतिः इति अनेन अजडस्य रक्षकः, जडस्य संरक्षिता शक्तिः पतिः वर्तते। पतिः भवति शिवचित् प्रकाशः। उपरि शुद्धविद्या मायोपरि भुवनेषु शुद्धात्वेषु ये अणवः ते पतयः भवन्ति। अपशुशक्तयः और पशुमातरः अपशुशक्तयः ते पतिः इति पदेन निर्दिश्यन्ते। पतयः। तव पतिः शिवचित् प्रकाशः। गुहायां स्वयं पतित्वेन शिवचित् प्रकाशः और तस्य पत्नीत्वेन भवत्याः तत्र गुहारूपेण भवत्याः तत्र निरूपणं विद्यते। यथा हृदयगुहायां स्वयं प्रकाशः परमात्मना ज्योतिरूपेण अवतिष्ठते, एवं हृदयगुहारूपिण्यां भवत्यां चित्प्रकाशात्मना शिवः अर्थात् त्वत्पतिरवतिष्ठते। तस्मिन् पूः अर्थात् तस्मिन् शरीरे हृदयगुहायां। सगुहायां शेत इति गुहाशयः अधिकरणे शेते इति पाणिसूत्राद् अच् प्रत्ययः। शेते अधिकरणे शेते अथवा अधिकरणे शेते। यच्च यस्तव पतिर्गुहाशयः प्राणिचक्रमखिलं स यस्य पूः। गुहाशयः, गुहायां शेते इति गुहाशयः, तत्र अधिकरणे शेते इत्यनेन अच् प्रत्ययः, शेते इति अच् प्रत्ययः, तेन गुहाशयः इति पदं व्युत्पाद्यते। अत्र किं मूलम् इति विद्यं कृष्णं जगत् शक्तिमयम् इत्येव उक्तं न विभागेन। अथवा प्राणिचक्रवसतिरेव शिवस्य पुरी इति कथनेन स्वयं च शिवस्य गुहाशयत्वेन जगन्नियामिका शक्तिरिव इति सर्वम् अनवद्यम्। तत्र शिवस्थाने शक्तिः, शक्तिस्थाने शिवः इति पर्यायत्वेन उभयोः मध्ये कस्यचित् अन्यसमस्य व्यवहारः आगमसम्मतम् इति उपरि उक्तं व्याख्यात्रिणा। अथेदानीं मायाशक्त्या बहिर्भासितं बाह्यं जगत् तदैव बिम्बतया परिकल्प्य तदाश्रितं प्रतिबिम्बं मानसम् इति सर्वस्यापि प्रमातुः एतद्द्वयं बाह्यमानसभेदेन भासयिष्यत इति शक्तिमाहात्म्यप्रदर्शनमुखेन शक्तिवैभवं विनेय जनेषु उपादिश्य तेषु अपि अकृत्रिम भक्तिभावोत्पादनाय तेन च बाह्याभ्यन्तरावभासनक्रमस्य सुखेन अवबोधनाय मातृस्तुतिम् आरचयति। भासितं जननिमायया बहिः, भासितं जननी मायया बहिर्, बिम्बमे तदनुकारि मानसम्,
बिम्बमेतदनुकारिमानसं माधुरे तदुभयं च बिम्बितम् मातुरे तदुभयं च बिम्बितं तावके वपुषि तद्वयं स्थितं यद्वयं स्थितम् तावकेव पुषियद्वयं स्थितं बहिर्बिंब और प्रतिबिंब मायया बहिर्बिंबम एतदनुकारी मानसम प्रतिबिंबम तो मातुः एतत् उभयं च बिंबितम् तत्र मातुः माता माता एव तत्र मातुः इति परोक्षं जननी इति सम्बुध्यन्तं वर्तते मातुः परप्रमातुरेव बिम्बप्रतिबिम्बरूपेण अवस्थितिर्भवति इति अस्य अस्मिन् सूचितम् मातुः एतदुभयं च बिंबितं तावकेव पुषयद्वयं स्थितौ तव शरीरे बिम्बप्रतिबिम्बयो यावस्थितिर्भवति तव शरीरे नाम भित्तिभूते भित्तिभूतायां त्वयि बिम्बप्रतिबिम्बयोः यत् युगपदेव अवस्थितिर्वर्तते तत्र बिम्बः तन्त्रसाररीत्या बिम्बः भवति स्वतन्त्रः प्रतिबिम्बः भवति परतन्त्रः बिम्बप्रतिबिम्ब स्वतन्त्र परतन्त्र स्वतन्त्र शिव परतन्त्र परतन्त्रः अनुप्रमातादिरूपेण यद् भवत्याः अवस्थितिर्वर्तते तद् भवत्या एव तावकी वपुषि एव तद्वयोः बिम्बप्रतिबिम्बयोः अवस्थितिर्वर्तते श्रवणं जी स्वामी चरण उल्लटे जी स्वामी परीकर्तुं निजं तत्त्वं स्वापीकर्तुं ततो वयम् एकीकर्तुं न किं कर्तुं विमर्शो जगति क्षमः विमर्शशक्तिः परमेश्वरस्य वस्तुतः परमेश्वरस्य ऐश्वर्यं यज्जनैः उच्यते कर्तुम् अकर्तुम् अन्यथा कर्तुं सामर्थ्यं भवति परमेश्वरस्य ऐश्वर्यं तत्तु परमेश्वरः स्वतः सप्रकाशात्मना अवस्थितः परमेश्वरः किमपि न कुर्यात् तस्य विमर्शात्मिका शक्तिरेव तत्सर्वं सम्पादयति परीकर्तुं निजं तत्त्वं निजतत्त्वं परीकर्तुम् अहमर्थम् इदन्तया अवबोधयितुं स्वात्मीकर्तुं ततो भयम् और इदन्तया अहमर्थस्य प्रतिपादनम् अहमर्थस्य इदन्तया प्रतिपादनम् इदन्ता अहन्तयोः उभयोः स्वात्मा भेदेन अभ्युपगमः एको कर्तुं न किं कर्तुं विमर्शो जगति क्षमः अर्थात् विमर्शशक्तिः अचिन्त्यशक्तिः परमेश्वरस्य वर्तते सा तत्सारे किं कर्तुम् असमर्थाः कर्तुम् अकर्तुम् अन्यते निजतत्त्वं परिकर्तुम् अन्यतया केनापि कर्तुं शक्यते किम् यद् नित्यत्वम् अहमर्थः तत् इदङ्कारास्पदत्वे इदङ्कारास्पदत्वं नेतुं कस्यापि सामर्थ्यं नास्ति प्रकृतेरन्यथा भावः न कदाचित् भविष्यति परीकर्तुं निजं तत्त्वं स्वात्मीकर्तुं ततो भयम् निजं तत्त्वं स्वात्मीकर्तुं उभयं परतत्त्वं निजतत्त्वं स्वात्मीकरोति और निजतत्त्वं परतत्त्वम् अत्यन्त उभयोः प्रतियोगित्वे अहमः इदन्तायाः अहमर्थस्य प्रतियोगित्वम् अहम् अन्तायाः प्रतियोगित्वं प्रसिद्धम् आगमेषु तु उभयोः ऐकीकारः अपि कर्तुं शक्यते कथं विमर्शशक्त्या यत्किमपि दुस्सम्पाद्यं दुर्घटं तत् विमर्शशक्त्या सर्वं सम्पादयितुं शक्यते हे जननी इच्छयैव जगत् सर्वान् इति सर्वाणि निगिरति उद्गिरत्यपि इच्छाशक्तिरेव निगिरति उद्गिरति निर्गिरणं भवति सृष्टिः और उद्गिरणं भवति संहारः इति रीत्या जगदसङ्गः स्वभावेत् मायया सुघटकार्यसम्पादिन्या ऐश्वर्यशक्त्या निवेशोन्मेषक्रियायां यथा जनस्य न कोऽपि आयासः तदैव सृष्टिसंहारस्वभाववत्या शक्तेः सृष्टिसंहारौ अनायाससाध्यावेव क्षणेनैव बाह्यान्तरतया तुलाकोटिषु तथागतं भजेते दृष्टिसृष्टिवादः स्फुरत्तावादसदृशम् एव वर्तते यद्वा यत्र संवित् शक्तिरेव इच्छा रूपेण स्वयं स्फुरति सा स्फुरत्ता तत् स्फुरत्तायां क्वचित् न भवति
तत्र अविद्याशबलं ब्रह्म ब्रह्मणो व्यक्तम् अव्यक्तात् महात्मातो अहङ्कार अहङ्कारात् पंचतन्मात्राणि पंचमहाभूतानि पंचमहाभूतेभ्यः अखिलं जगत् तत् क्रमशः सृष्टिः तद् न भवति एकस्मिन् एव ऐश्वर्यशक्त्या निमेषोन्मेषक्रियायाः एकमुष्टं युगपत्येव तत्र सम्पादनं भवति सृष्टिसंहारौ अनायाससाध्या एव यत्र संकल्पेनैव सृष्टिर्भवति तत्र घटनिर्माणाय कुलालादीनां दण्डचालनचक्रचालनं मरुकटि शिरः कम्पन कटिचालन इत्यादीनां तत्र आवश्यकता न भवति व्यापारः तत्र नापेक्षते तत्र संकल्पेनैव यत् जायते तद्भवति अनायाससाध्यम् अनायाससाध्याव एव क्षणेनैव बाह्याभ्यन्तरतया तुलाकोटिरिव गतागतं भज्यते बहिर्भासितं बाह्यं मिथ्याख्यया प्रथमानं जगद्बिम्बं तदनुकारी मानसं प्रतिबिम्बात्मकम् मनसो अमूर्ततया ततो जातस्तस्यान्तरत्वम् इति ख्यापनेऽपि दोषः नास्ति तदेवं सर्वस्यापि सकलप्रमातृतापन्नस्य जनस्य माया अवभासित बाह्यजगतं अवलम्बेन बिम्बप्रतिबिम्बभावौ बिम्बाश्रयभूषौ भाति इति सावकी वपषि हे भगवति तव शरीरे बिम्बप्रतिबिम्बयोः एव अवस्थानं भवति इति अस्य श्लोकस्य तात्पर्यम् इदानीं बिम्बप्रतिबिम्बभावस्य लोकोपयोगितया स्वच्छस्वातन्त्र्यचिदात्मनि तस्य अनावश्यकत्वं प्रतिपादयन् बिम्बप्रतिनियतप्रतिबिम्बसमर्पणात्मक व्यवहारस्य अपेक्षया व्यवहारस्य उपेक्षा एव श्रेयस्करी बिम्बप्रतिबिम्बभावस्य लोकोपयोगिता वर्तते स्वच्छस्वातन्त्र्यचिदात्मनि तस्य बिम्बप्रतिबिम्बभावस्य कश्चित् उपादेयता अपि नास्ति तत् प्रतिपादनाय तत् केवलं मुकुरनगरवत् यद्वा विश्वं दर्पण दृश्यमाननगरी इत्यादि केवलं शिष्यबुद्ध्यादौ अवताराय एव तत् ये किं तत्र भवति तस्य रूपकं वर्तते रूपकाप्तो उत्प्रेक्षा वर्तते किन्तु बिम्बप्रतिनियत प्रतिबिम्बसमर्पणात्मक व्यवहारस्य अपेक्षया एव तत् अस्य वर्णनं भवति और अन्यत् स्वातन्त्र्यचिदात्मनि तस्य बिम्बप्रतिबिम्बभावस्य कश्चित् उपादेयता नास्ति अस्य निरूपणाय अग्रिमं श्लोकं प्रवृत्तं वारिवन्यमुकुरादिशि स्फुटा वारिवन्निमुकुरादिषु स्फुटा स्वच्छवस्तुषु कुमारिबिम्बता वत्सवस्तुषु कुमारी बिम्बिता मन्त्रिता सह परिच्छदेन यत् मन्त्रिता सह परिच्छदेन यत् तेन बिम्बमनवेक्षितं तव तेन बिम्बमनवेक्षितं तव बिम्बप्रतिबिम्बभावस्य न्यक्कारस्य का आवश्यकता भवतु नाम बिम्बत्वेन बिम्बप्रतिबिम्ब जगद्बिम्बं मानसे प्रतिबिम्बितम् अस्य का हानिः भवति तत्र उक्तं स्वच्छवस्तुषु कुमारी बिम्बता बिम्बता नाम कुमारी इति कुत्सितं मारयति इति कुमारी कुत्सितम् असदाग्रहं भवति असदाग्रहम् अन्यथा प्रतिपादनम् अन्यथा ग्रहणं शास्त्राणाम् अन्यथा प्रतिपादनं भवति कुत्सितं तं मारयति इति कुमारी यद्वा कुत्सितं भवति निस्तरंगे निस्तरंगे पौर्णशशधर इव यः प्रस्फुरन् निस्तरंग निस्तरंग प्रस्फुरणे यत् उच्छलं सुशिक्षोन्मेषादि यत् तरंगः भवति सुशिक्षोन्मेषः जायते तद् भवति कुत्सितम् अकुत्सितं भवति निस्तरंग तया आनंद स्वरूप विश्रांति तो तस्मिन् यत् उच्छलं सुशिक्षोन्मेषः जायते तं संवरत् तं मारयति तं रुन्धते इति भवति कुमारी कुत्सितं मारयति इति कुमारी स्वच्छवस्तुषु कुमारी अत्र कुमारी इति सम्बुध्यन्तं वर्तते हे कुमारी वारी जले प्रतिबिम्ब्यते वह्नौ अत्र वह्नि इति उक्ते सति मन्ये वह्नि इति कश्चित् मणि इत्यादीनाम् उल्लेखः भविष्यति वह्नौ तु प्रतिबिम्बः न भवति वा मुकुरादिषु दर्पणादिषु स्वच्छवस्तुषु या बिम्बता भवति
मंत्रिता सह तेन परिच्छदेन यत् तेन बिम्बमनवेक्षितं तव। इच्छाशक्ति रुमा कुमारी इति शिवसूत्रं वर्तते। आदर्शः खड्गः वन्यादिप्रतिबिम्बवस्तुनो प्रतिबिम्बतं फलति तत्र वारि वन्यादिप्रतिबिम्बितं प्रतिबिम्बसमर्पकेषु वन्यादीनां प्रकाशे बिम्ब प्रकाशितः बिम्बः वारि जल और दर्पण खड्गदर्पणादौ प्रतिबिम्बते अतएव वन्ये इत्यस्य समावेशः वर्तते। अस्य पाठान्तरे वारि बाह्य मुकुरादिषु स्फुटा इति वन्येति स्थाने बाह्य यदि पाठः स्यात् तर्हि स्पष्टतरः अर्थः प्रतिभाति। मन्त्रिता सह परिच्छदेन यत् तेन बिम्बमनवेक्षितं तव। अस्य व्याख्यानस्य अस्य श्लोकस्य च विचारः श्वः भविष्यति। ओम नमोऽहं पदार्थाय लोकानां सिद्धिहेतवे सच्चिदानन्दरूपाय रूपाय परमात्मने। ओम नमः शिवाय सततं पंचकृत्यविधायिने चिदानन्दघनस्वात्म परमार्थवासिने। Veramente Sancho, no, no. Veramente Swami, namo.